ऋग्वेदोक्तम देवी सूक्तम ओम अहमित्यष्टर्चस्य सूक्तस्य बागां भृणि ऋषिः सच्चित्सुकात्मकः सर्वगतः परमात्मा देवता द्वितीयाया रुचो जगती शिष्टानां तृष्टुप्चन्दः देवी माहात्म्यपाठे विनियोगः ध्यानम् ॐ सिंहस्था शशिशेखरा मरकतप्रज्ञेश्चतुर्भिर्भुजैः शङ्खं चक्रधनुःशरांश दधति नेत्रैस्त्रिभिशोभिता आमुक्ताङ्गदहारकङ्कणरणत्काञ्चीरणन्नोपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोल्लसत्कुण्डला देवी सूक्तम् ॐ अहं रुद्रेभिर्वसुभिश्चराम्य अमादित्यैरुत विश्वदेवैः अहं मित्रावरुणो भाभिभर्म्यहमिद्राग्ने अहमश्विनो भा अहं सोममाहनसं भिभर्म्यहं त्वष्टारमुतपूषणं भगम् अहं ददामि द्रविणं हविष्मते सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्रिये सङ्गमणि वसूनां चिकितुषे प्रथमाय ज्ञियानां तां मा देवा व्यदधु पुरुत्रा भूरिस्तात्रां भूर्यावेशयन्ति मया सोऽन्नमत्तियो विपश्यति यः प्राणिति यं शृणोत्युक्तम् अमन्तवो मां तवपक्षियन्ति क्षुधि श्रुतश्रद्धिवं ते वदामि अहमेव स्वयमिदं वदामि जुष्टुम् अहमेव स्वयमिदं वदामि जुष्टम् देवेभिरुतमानुषेभिः यं कामये तं तमुग्रं कृणोमि तं ब्रह्माणं तं ऋषिं तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे शर्वे हन्तवाऊ अहं जनाय समधं कृणोम्यहं ध्यावा पृथिवी आविवेश अहं सुवेपितरमस्य मूर्धन्मम योनिरप्स्वन्तः समुद्रे ततो वीतिष्ठे भुवनानुविश्वोत्तामूं द्यां वर्ष्मणोप स्पृशामि अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवापरयेना पृथिव्यै तावति महिना सम्भभूव